स्वस्तिवाचनं। श्रीगणेशाय नमः। आनो भद्राः क्रतवो जन्तु विश्वतो दब्धासो अपरीतास उद्वेदाः देवानो यथा सदमिद्वृदे आसन्नप्रायुवोरक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्जूयतां देवानागुरातिरविनो निवर्ततां मह देवानागुसख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमये वयं भगं मित्रमदितिन्दक्षेमाश्रितं अर्जमनं वरुणघ्नु सोममश्विना सरस्वतीनाः सुभगामयस्करत् तन्नो वातो मयो भुवातु भेकजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं दिक्ष्णिया युवं तमीशानं जगतस्तस्तु कस्पतिं देयञ्जिन्वमवसेहुमये वयं पुकानो यथा वेदसामसद्वृदेरचिता पायुरदब्धः स्वस्ताय स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रेगदस्वामरुतः पृष्णिमातरः शुभं जावानो विदते कुजग्मयः अग्निर्जुवा मानवः शूरचक्षसो विश्वेनो देवावसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभृजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनु बिर्वसेमहि देवहितं जदायुः शतमनु शरदो अन्ति देवा यत्र न चक्रजरसं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारिरेकदार्युगन्तो अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितं मह द्यौ शान्तिरन्तरिक्षगु शान्तिः पृथिवी शान्तिरापः शान्तिरोकदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिः जतो जतः समीहसे ततो नो अभयं कुरु सन्न कुरु प्रजाभ्यो भयन्नः पशुभ्यः। ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वचो मम आहम जानि गर्भधमा त्वमजासि गर्भधम्। ॐ अम्बे अम्बिके अम्बालिके नमानयति कश्चन स्वस्त्य शोकः सुभद्रिकां काम्पीलवासिनीम्। ॐ गणेशाम्बिकाभ्यां नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ वाणीरण्यगर्भाभ्यां नमः। ॐ शचीपुरन्द्राभ्यां नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ वासुदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। मातृ पितृ गुरु चरणकमलेभ्यो नमः। हरि ओं। सुमुखस्य कपिलो गजकर्णक लम्बो तथा विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणादेशो बालचन्द्रोदानं द्वासैतानि नामानि ये पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे देव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवरदं ध्यायेत् सर्वविघ्नोपशान्तय। अभिषिप्तार्थसिद्धार्थ पूजित यशुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्यत्र्यम्बके गौरी नारायणी नमस्तुते। सर्वदा सर्वकार्येषु नास्ति मङ्गलं येषां हृदि सुभगवान् मङ्गलाय तनोहरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रिगयुः स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय यशां निवरस्यामोदयस्तो जनार्दन। यत्र योगेश्वर कृष्ण यतो श्री विजय दूति दुर्वानितिर्मतिर्मम अनन्या चिन्तयन्तो मां यजना पर्युपासते तेषां नित्याभियुक्तानां योगं श्यं स्मृते सकलकल्याणं भाद्रं यत्र जायते पुरुषं तं नित्यं वज्रामि शरणं हरि। सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वरा देवादिसन्तो न सिद्धिं ब्रह्मेशान जनार्दन। विश्वे सम्माधवं धन्यं दण्डपाणिं च भैरवं वन्दे काशीगुहां गं गां भवानी मणिकर्णिकाम्। अगजानन्दनं देवं वन्दे गजगजाननं यत्कृपाले सतः सर्वे सिद्धिं गच्छति साधकाम्। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्रीमन्महागणाधिपतये नमः। ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः। सुशान्तिरभवन्तु सर्वारिष्टशान्तिरभवन्तु सर्वारिष्टशान्तिरभवन्तु।